ष्टगपदे त्रिपदेशाय दृष्पदे अष्टापदे नवपदे पगोभुजे सद्राक्षराय परमेभ्यो मन् ओन्वाचमयनेत्रदेवाः शास्त्रसरोभावमन् वेयमूर्य गाना येनुर्वाणत्वानुपयुष्ठुदैव ओम ैर्बलभ्तिर्मनोज वैराजा जम ममो ओं ब्रह्मज्ञानम प्रथम पुराता सुषे मदस्ोवे नहाजिया उपम्रविशा तोन सत्मिता मृषपोरयीना अंतरक्म स्वूप आविवेदरभ्य क्षत्रिवश प्र्मा ब्रह्मगंडम ब्रह्मण वर्तयनता ब्रह्म सेवा नयनयद ब्रह्मण गन्द्रमदन आत्मनालोका अंदर्विद

यत्सोदं यस्य भव्यं तु मृगद्वस्ये गानः यतन्मेनानुरोदते देवावानस्य महिमा ॐ नारायणाय विद्मगे वायुदेवाय धीमहे तन्नो विन्न प्रचोदयादन्

मस्रेरुदाध्यायं कृष्णममामङ्गस्य अमेरय अनुस्तुः शङ्कर्षणमूर्तिस्वरूपो यो सामादित्य परमपुरुषस्य एकरुद्रो देवता नमस्ति वादराये भक्तिये महादेवाय जि कीलकं श्रीसां प्रसदाशिवप्रकाशसिद्ध्यर्थे जतर्ण ओम आग्निगोत्रात्मनेंगुष्टा नमः, दर्शपूर्णमात्म मध्यम नम ओं सास्यात्मने मध्यम ओम मूलभगतवंतामने दर्शने नम ओं मरदार पष्टाप्या नमः ॐ मानमपत्कलान्दभवनब्रह्माण्डमावेद योगे पाणिगलिङ्गमौले व्रज योर्णेन्दवान्तामृदये अतोवाभ्रदमे गीषमनुषं रुद्राणवादामन् ध्याये चेष्टिरये ध्रुवदं यद्रोभयं चेत् वम् ब्रह्माण्डव्याप्तदेवावहिलयि मरुज भाषमाणा भुजन्दैः कण्ठे गालागवर्ताकलिल सुविगला षट्गो